श्री परमात्मने नमः। अथ अष्टादश श्लोकी गीता। अर्जुन उवाच। निमित्तानि च पश्यामि विपरीतानि केशव, न च श्रेयोनु पश्यामि हत्वा स्वजन माहवे। श्री भगवान उवाच। योगस्थः कुरु कर्माणि संगम त्यक्त्वा धनंजय, सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते। कर्मेन्द्रियाणि संयम्य यगास्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः, ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः, विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु, युक्तस्वप्नावबोधस्य योगो भवति दुःखः। दैवी हेषा गुणमयी मम माया दुरत्यया, मामेव ये प्रपद्यन्ते माया मे तां तरन्ति ते। अग्निर्ज्योतिरः शुक्ला षण्मासा उत्तरायणम्, तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्म विदो जनः। अपि चेत् सुदुराचारो भजते मामनन्यभाक्, साधुरेव स मन्तव्यः सम्यग् व्यवसितो हि सः। यो माम जमनादिञ्च वेत्ति लोकमहेश्वरम्, असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते। मत्कर्म कृन्मत्पर्मो मद्भक्तः सङ्गवर्जितः, निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। श्रेयो हि ज्ञानमभ्यासान् ज्ञानाध्यानं विशिष्यते, ध्यानात् कर्म फलत्यागस्त्यागाच्छान्तिरनन्तरम्। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत, क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। मां च यो व्यभिचारेण भक्तियोगेन सेवते, सा गुणान् समतीतैतान् ब्रह्म भूयाय कल्पते। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः, द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्ति मूढाः पदमव्ययं तत्। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः, न स सिद्धिम् अवाप्नोति न सुखं न परां गतिम्। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः, भावसंशुद्धिरित्येत तपो मानसमुच्यते। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। गीता महात्म्यः। गीतासारमिदं पुण्यं, यः पठेत् सुसमाहितः विष्णुलोकमवाप्नोति भयशोकविनाशनम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशश्लोकी गीता।